श्रीरामदूत आञ्जनेयस्तोत्रम्। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्टाकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम्। रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालवेद्यम्। रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं। खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्। इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम्। इं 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 चित्तस्वरूपं सकलदिशयशं रामदूतं नमामि। शं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं। शं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम्। शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम्। शं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम्। हं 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 आत्मरात्मं रविशशिनयनं रम्यगम्भीरभीमम्। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम्। हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्टाकरालं। रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रम्। रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालवेद्यम्। रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं। खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं। खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं। खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम्। इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम्। इं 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 सिंहनादम् अमृतकरतलम् आदि अत्यन्तप्रकाशम्। इं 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 चित्तस्वरूपं सकलदिशयशं रामदूतं नमामि। शं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं। शं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयम्। शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम्। शं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारम्। हं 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 आत्मरात्मं रविशशिनयनं रम्यगम्भीरभीमम्। हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालम्। हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्टाकरालं। रं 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 रम्यतेजं
गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालवेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अन्त्यप्रकाशम् इं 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 चित्तस्वरूपं सकलदिशयशं रामदूतं नमामि। शं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 आत्मरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। रं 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 रक्तवर्णं दिनकरवदनं तीक्ष्णदष्टाकरालं रं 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 रम्यतेजं गिरिचलनकरं कीर्तिपञ्चादिवक्त्रं रं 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 राजयोगं सकलशुभनिधिं सप्तवेतालवेद्यं रं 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 राक्षसान्तं सकलदिशयशं रामदूतं नमामि। खं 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 खड्गहस्तं विषज्वरहरणं वेदवेदाङ्गदीपं खं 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 खड्गरूपं त्रिभुवननिलयं देवतासु प्रकाशं खं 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 कल्पवृक्षं मणिमयमुकुटं मायमायास्वरूपं खं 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 कालचक्रं सकलदिशयशं रामदूतं नमामि। इं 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 इन्द्रवन्द्यं जलनिधिकलनं सौम्यसाम्राज्यलाभम् इं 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 सिद्धियोगं नतजनसदयम् आर्यपूज्यार्चिताङ्गम् इं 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 सिंहनादम् अमृतकरतलम् आदि अत्यन्तप्रकाशम् इं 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 चित्तस्वरूपं सकलदिशयशं रामदूतं नमामि। शं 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 साक्षिभूतं विकसितवदनं पिङ्गलाक्षं सुरक्षं शं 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 सत्यगीतं सकलमुनिनुतं शास्त्रसम्पत्करीयं शं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपं शं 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 सावधानं सकलदिशयशं रामदूतं नमामि। हं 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 हंसरूपं स्फुटविकटमुखं सूक्ष्मसूक्ष्मावतारं हं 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 आत्मरात्मं रविशशिनयनं रम्यगम्भीरभीमं हं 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 अट्टहासं सुरवरनिलयम् ऊर्ध्वरोमं करालं हं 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 हंसहंसं सकलदिशयशं रामदूतं नमामि। इति श्रीरामदूत आञ्जनेयस्तोत्रं सम्पूर्णम्।